शिवाकृते चम्पानाथः सोमनाथो वृद्धिनाथो विभावसो चिरनाथः चारुरूपः कवेश कवितापतिः हृद्यनाथो विभानाथो विश्वव्यापी चराचरः चारुसिंहश्चारुनाथश्चित्रनाथश्चिरन्तपः शक्तिनाथो बुद्धिनाथश्चित्ता सर्वगुणाशय जयदेशो जयाधारो जयादाता सदा जय जपाधीशो जपाधारो जपदाता सदा जपः शङ्खनाथः शङ्खनादः शङ्खरूपो जनेश्वरः सोऽहं रूपश्च संसारे सुस्वरूपः सदा सुखी ओंकार इन्द्रनाथश्च इन्द्ररूपः शुभः सुदे जकारो जञ्जपकश्च झाकारो मृत्युजिन्मुनिः टङ्कारः तण्डनाथश्च टूकारो टोपतिष्ठरः ठकारो ठण्डनाथश्च ठन्नाथः ठमयश्च डमयो डमयो नित्यो डवाद्यो डमरो प्रिया वदप्रदाभयो भोगो भवो भीमो भयानकः दण्डधारे दण्डरूपो दण्डसिद्धो गुणाशय दण्डो दण्डमयो दम्यो दरूपो दमनो दमः णकारो नन्दनाथश्च बुधनाथो निरापदः नन्दी भक्तो नमस्कारो सर्वलोकप्रियो नरः थकारो थकारः स्तुत्यो जुता जिष्णुर्जितो गते थ सेवे थन्त शब्दश्च थवासे जित्वरो जय दानदो दान सिद्धोदः दयो देन प्रियो दमः अदीनो दिव्यरूपश्च दिव्यो दिव्यासनो द्युते दयालुर्दयितो दान्तो दूरो दूरेक्षणो दिनं दिव्यमाल्यो दिव्यभोगो दिव्यवस्त्रो दिवापतिः दकारो धनदाता च धनदो धर्मदो धन धनी धर्मधरो धीरो धराधीशो धराधरः धीमान् श्रीमान् धरधरो द्वन्द्वनाथो धमोद्धरः धर्मिष्ठो धार्मिको धुर्यो धीरो धीरो गनाशनः सिद्धान्तकृत्तच्छुद्धमतिः शुद्ध शुद्धैकरः कृते अंधकार हरो हर्षो हर्षवन् हर्षित प्रजा पाण्डुनाथ पीतवर्णः पाण्डोः पन्नघाचनः प्रसन्नास्य प्रपन्नार्थे हर परम पावनः फङ्कारः फूकारः पाता फणीन्द्र फल संस्थिता फणिराजः फलाध्यक्षो फलदाता फले फल बं बं प्रियो बकारश्च वामनो वारुणो वरः वरदस्तु वराधीशो बालो बालप्रियो बलः वराहो वारुणीनाथो विद्वन् विद्वत्प्रियो बले भवानी पूजको भौमो भद्राकारो भवान्तकः भद्रप्रियोर्भकानन्दो भवानी पतिसेवकः भवप्रियो भवाधीशो भवो भव्यो भयापः महादेव प्रियो मान्यो मननीयो महाशय महायोगी महाधीरो महासिद्धो महाशय मनोगम्यो मनस्वी च महामोदमयो महा मार्गप्रियो मार्गसेवी महात्मा मुदितो मलः मध्यनाथो महाकारो मकारो मखपूजितः मखो मखकरो मोहो मोहनाशो मरुत्प्रियः यकारो यज्ञकर्ता च यमो यागो यमप्रियः यशोधरो यशस्वी च यशोदाता यशः प्रियः नमस्कार प्रियो नाथो नरनाथो निरामयः नित्ययोगरतो नित्यो नन्दिनाथो नरोत्तमः रमणो रामनाथश्च रामभद्रो रमापतिः राम राम रवो राम रामो रामराधन तत्पर राजीवलोचनो रम्यो राघवेत्तारतीश्वरः राजधर्मप्रियो राजनीतितत्त्वविशारदः रञ्जको रणमूर्तिश्च राज्यभोगप्रदः प्रभो रमाप्रियो रमादाता रमाभाग्यविवर्धनः रक्तचन्दनलिप्ताङ्गो रक्तगन्धानुलेपनः रक्तवस्त्रविलासी च रक्तभक्तफलप्रदः अतीन्द्रियो विश्वयोने रमेयात्मा पुनर्वसुः
सत्यधर्मो बृहद्रूपो नैकरूपो महीधर अदृश्यो व्यक्तरूपश्च विश्वबाहो प्रतिष्ठिता अतुलो वरदस्तार परर्दिस्तु शुभेक्षणः हिरण्यगर्भः प्रणयो धर्मो धर्मविदुत्तमः वत्सलो वीरः सिंहः स्ववशो भूरि दक्षिणः गंगाधर गुरुर्गेयो गतरागो गतस्मयः सिद्धगीतः सिद्धकथो गुणपात्रो गुणाकर दृष्टः श्रुतो भवद्भूतः समबुद्धिः समप्रभः महावायुर्महावीरो महाभूतस्तनुस्थितः नक्षत्रेशः सुधानाथो दवः कल्पान्तभैरवः सुधन्वा सर्वदिग्द्रष्टा वाचस्पतिरयो निज शुभांगा शेखरः श्रेयः सत्कीर्तिः शाश्वतः स्थिरा विशोकः शोकः शान्तः कामपालः कलानिधि विशुद्धात्मा महायज्ञ ब्रह्मज्ञो ब्राह्मणः प्रियः पूर्णः पूर्णकरः स्तोता स्तुतिस्तव्यो मनोजवः ब्रह्मण्यो ब्राह्मणो ब्रह्म सद्भूते सत्पराक्रमः प्रकृतिः पुरुषो भोक्ता सुखदः शिशिरः समः सत्त्वं रजस्तमः सोमो सोमपः सौम्य दर्शनः त्रिगुणस्त्रिगुणातीतो त्रयी रूपस्त्रिलोकपः दक्षिणः पेशलः स्वास्यो दुर्गो दुःस्वप्ननाशनः जितमन्युर्गम्भीरात्मा प्राणभृद्व्यादिशो दिशः मुकुटे कुण्डले दण्डे कटके कनकाङ्गदे अह संवत्सरः काल ज्ञापको व्यापकः कविः भूर्भुवः स्वः स्वरूपश्च आश्रमः क्षमणः क्षमो क्षमायुक्तो क्षयः क्षान्तः कृशस्थूलो निरन्तरः सर्वगः सर्ववित् सर्वः सुरेशश्च सुरोत्तमः क्षमात्मा संमितः सत्य सुपर्वा शुचिरच्युतः सर्वादेः शर्म कृच्छन्तो शरण्याय शरणार्तिः शुभलक्षणयुक्ताङ्गः शुभङ्गः शुभदर्शनः पावकः पावनो भूतो महाकालो महापः लिङ्गमूर्तिरलिङ्गात्मा लिङ्गालिङ्गात्मविग्रह कपालमालाभरणः कपाले विष्णुवल्लभः कालाधीशः कालकर्ता दुष्टावग्रह कारकः नाट्यकर्ता नटवरो नाट्यशास्त्रविशारदः अतिरागो रागहेतुर्वीतरागो विरागवित् वसन्ताकृद्वसन्तात्मा वसन्तेशो वसन्तदः जीवाध्यक्षो जीवरूपो जीवो जीवप्रदः सदा जीवबन्धहरो जीव जीवनं जीव संशयः वज्रात्मा वज्रहस्तश्च सुपर्णः सुप्रतापवान् रुद्राक्षमालाभरणो भुजङ्गाभरणप्रियः रुद्राक्ष वक्षा रुद्राक्ष शिरा रुद्राक्ष भक्षकः भुजङ्गेन्द्रलसत्कर्णो भुजङ्गवलयावृतः भुजङ्गेन्द्रलसत्कर्णो भुजङ्गाकृतभूषणः उग्रोऽनुग्रो भीमकर्मा भोगे भीमपराक्रमः मेध्मोऽवद्यो मोदशक्तिर्निर्द्वन्द्वो मोदविक्रमः कल्प्यो कल्प्यो निराकल्पो विकल्पः कल्पनाशनः कल्पाकृतिः कल्पकर्ता कल्पान्तः कल्परक्षकः सुलभो असुलभो लभ्यो लभ्यो लाभप्रवर्धकः लाभात्मा लाभदो लाभो लोकबन्धुस्त्रयेतनो भूषयोन्नमयो भोकृन् कमनीयो महीतनो विज्ञानमय आनन्दमय प्राणमयोन्नदः दयासुदार्दनयनो निराशीर परिग्रह पदार्थवृत्तिराशास्यो मायावी मूकनाशनः हितैषे हितकृतयुग्यो परार्थैक प्रयोजनः कर्पूरगौरपरदो जटामण्डलमण्डितः निष्प्रपञ्चे निराधारो सत्त्वेषु सत्त्ववित्सदः समस्त जगदाधारो समस्तानन्दकारणः मुनिवन्द्यो वीरभद्रो मुनिवृन्दनिसेवितः मुनिहृत्पुण्डरीकस्थो मुनिसङ्घैकजीवनः
उच्चैर्घोषो घोषरूपः पत्तेशः पापमोचनः ओषधीशो गिरिशयः कृत्स्नवेतः शुचिस्मितः अरण्येशो परिचरो मन्त्रात्मा मन्त्रवित्तमः प्रलयानलकृतपुष्टः सोमसूर्याग्निलोचनः अक्षोभ्यः क्षोभारहितो भस्मोद्दोलितविग्रहः शार्दूलचर्मवसनः सामगप्रियः कैलासशिखरावासो स्वर्णकेश सुवर्णदृक् स्वतन्त्रः सर्वतन्त्रात्मा प्रणतार्ते पभञ्जनः निकटस्थो अतिदूरस्थो महोत्साहो महोदय ब्रह्मचारी दृढाचारी सदाचारी सनातनः अपदृश्य पिङ्गलक्ष्य सर्वधर्मफलप्रदः अविद्यारहितो विद्या संशय क्षेत्रपालकः गजारे करुणासिन्धो शत्रुघ्नः शत्रुपातनः कमठो भार्गवः कल्के ऋषभः कपिलो भवः शून्य शून्यमयः शून्य जन्मा शून्य लयो लय शून्याकारः शून्यदेवो प्रकाशात्मा निरेश्वरः गोराजो गोगणोपेतो गोदेवो गोपतिप्रियः गवीश्वरो गवादाता गोरक्षकारको गिरे चेतन